48. Hare Krishna everyone. We are learning Srimad Bhagavatam, important verses. We are in the 10th canto. Today we will learn the 48th shloka, 82nd chapter from 10th canto onwards. All of you repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Ahuhu cha te Nalina Nabha Pada Aravindam Yoga Ishwaraihi Hridi Vichintyam Agadha Bodhaihi Samsara Kupa Patitah Uttarana Avalambam Geham Jusham Api Manasi Diyat Sada Naha. Let us see the meaning. The gopis spoke thus: Dear Lord, whose navel is just like a lotus flower, your lotus feet are the only shelter for those who have fallen into the deep well of material existence. Your feet are worshipped and meditated upon by great mystic yogis and highly learned philosophers. We wish that these lotus feet may also be awakened within our hearts, although we are only ordinary persons engaged in household affairs. Let us learn line by line. Ahuscha Nalina Nabha Padara Vindam. Yogeshwarair Hridi Vichintyam Agadha Bodhaihi. Samsara Kupa Patitotaranavalam. Patitotaranavalam. Combination of 4-5 words it is. Patitotaranavalam. Geham Jusham Api Manasyudiyat Sadanaha. Two lines. Ahushchate Nalina Nabha Padara Vindam Yogeshwarair Hridi Vichintyam Agada Bodhaihi. Nalina Nabha Padara Vindam Samsara Kupa Patitotaranavalam Taranavalam Geham Jushamapi Manasudiyat Sadanaha.
संसारकूपपतितोत्तराळमम्बम् ईदृशम् पूरा श्लोक अच्छी तरह से सुनकर दोहराना। आहुश्चते नलिननाभपदारविन्दम् योगैश्वरैर्हृदि विचिन्त्यम् अगाधबोधैः संसारकूपपतितोत्तरणावलम्बम् गेहं जुषामपि मनस्सुदीयात् सदा नः। आहुष्यते Learn it in the tune line by line. आहुश्चते नलिननाभपदारविन्दम् आहुश्चते नलिननाभपदारविन्दम् योगेश्वरैर्हृदि विचिन्त्यम् अगाधबोधैः योगेश्वरैर्हृदि विचिन्त्यम् अगाधबोधैः संसारकूपपतितोत्तरणावलम्बम् संसारकूपपतितोत्तरणावलम्बम् गेहं जुषामपि मनस्युदीयात् सदा नः। गेहं जुषामपि मनस्युदीयात् सदा नः। Two lines together. आहुश्चते नलिननाभपदारविन्दम् योगेश्वरैर्हृदि विचिन्त्यम् अगाधबोधैः आहुश्चते नलिननाभपदारविन्दम् योगेश्वरैर्हृदि विचिन्त्यम् अगाधबोधैः संसारकूपपतितोत्तरणावलम्बम् गेहं जुषाम् अपि मनस्युदीयात् सदा नः। संसारकूपपतितोत्तरणावलम्बम् गेहं जुषामपि मनस्सुदीयात् सदा नः। पूरा श्लोक। आहुश्चते नलिननाभपदारविन्दम् योगेश्वरैर्हृदि विचिन्त्यम् अगाधबोधैः संसारकूपपतितोत्तरणावलम्बम्
गेहं जुषाम् अपि मनुष्युदीयात् सदा नः आहुष्यते योगेश्वरे विचिन्त्य विचिन्त्य संसारकूपपतितोत्तराङ्गम् Once more. आहुश्चते नलिननाभपदारविन्दम् योगेश्वरै हृदि विचिन्त्यम् अगाधबोधैः संसारकूपपतितोत्तरणावलम्बम् गेहं जुषाम् अपि मनस्सुदीयात् सदा नः आहुष्यते नलिननाभपदारविन्दम् योगेश्वरे विचिन्त्यमगाधबोधैः संसारकूपपतितोत्तराङ्गम् गेहं जुषामपि मनसुदीयः सदा नः. Next verse, chapter 84, the sages' teaching at Kurukshetra, 10.84.13. Yasya Atma यस्य आत्मा Buddhihi बुद्धिः Punape पूर्णपे Tridhatuke त्रिधातुके Svadhihi स्वधीः Kalatra Adishu कलत्र आदिषु Bhaume Ijya sorry. Bhaume Ijya Dhihi Yat Tirtha Buddhihi Salile Na Karhichit नाकर्षिचित् Janeshu जनेषु Abhijneshu अभिज्ञेषु Saha Eva सः एव Gaha गः Karaha. करः. Let us see the translation. One who identifies himself as the inert body composed of mucus, bile, and air, who assumes his wife and family are permanently his own, who thinks an earthen image or the land of his birth is worshipable, or one who sees a place of pilgrimage as merely the water there, but who never identify himself with, feels kinship with, worships, or even visits those who are wise in the spiritual truth. Such a person is no better than a cow or an ass. Let us learn line by line. यस्यात्म बुद्धि कुणपे त्रिधातुके त्रिधातुके स्वधी कलत् कलत् कलत्रादिषु भौम इज्यधीः कलत्रादिषु भौम यत् तीर्थ बुद्धि सलिले न कर्हिचित् जनेष्वभिज्ञेषु स एव गोखरः
यस्यात्मबुद्धि गुणपे त्रिधातुके स्वधी कलत्रादिषु भौम इज्यदीः यस्यात्मबुद्धि धातुके कलत्रादिषु भौमहि यत्तीर्थबुद्धि सलिलेन कर्हिचित् जनेष्वभिज्ञेषु स एव गोखरः यत्तीर्थबुद्धि सलिलेन जनेष्व अभिजातीषु स एव गोकरः पूरा श्लोक यस्यात्मबुद्धि कुणपे त्रिधातुके स्वधि कलत्रादिषु भौम इज्यधीः यत्तीर्थबुद्धि सलिलेन कर्हिचित् जनेष्वभिज्ञेषु स एव गोकरः यस्यात्मबुद्धि धातुके स्वधि कलत्रादिषु भौम इज्यधीः सलिलेन कर्हिचित् एव गोकरः Let us learn line by line in the tune. यस्यात्मबुद्धि कुणपे त्रिधातुके यस्यात्मबुद्धि कुणपे त्रिधातुके स्वधि कलत्रादिषु भौम इज्यदीः स्वधि कलत्रादिषु भौम इज्यधीः यत्तीर्थबुद्धि सलिलेन कर्हिचित् यत्तीर्थबुद्धि सलिलेन कर्हिचित् जनेष्वभिज्ञेषु स एव गोखरः जनेष्वभिज्ञेषु स एव गोकरः Together. यस्यात्मबुद्धि कुणपे त्रिधातुके स्वधि कलत्रादिषु भौम इज्यधीः यस्यात्मबुद्धि कुणपे त्रिधातुके स्वधि कलत्रादिषु भौम इज्यधीः यस्यात्मबुद्धि कुणपे त्रिधातुके स्वधि कलत्रादिषु भौम इज्यधीः यस्यात्मबुद्धिः कुणपे त्रिधातुके स्वधि कलत्रादिषु भौम इज्यधीः यत्तीर्थबुद्धि सलिलेन कर्हिचित् जनेष्वभिज्ञेषु स एव गोकरः यत्तीर्थबुद्धि सलिलेन कर्हिचित् जनेष्वभिज्ञेषु स एव गोकरः पूरा श्लोक
यस्यात्मबुद्धि कुणपे त्रिधातुके स्वधिकलत्रेष दिशो भौम इज्जदीः यत्तीर्थबुद्धिः सलिलेन कर्हि चेत् जनेष्वविज्ञेषु स एव गोखरः यस्यात्मबुद्धिः कुणपे त्रिधातुके स्वदेहकलत्रदिषु भौम इत्यादिः यत्तीर्थबुद्धिः सलिलेन कर्हि स्वाविघ्नेषु स एव गोकरः। One more attempt. यस्यात्मबुद्धिः कुणपे त्रिधातुके स्वधिकलत्रादिशो भौम इज्जदीः यत्तीर्थबुद्धिः सलिलेन कर्हि चेत् जनेष्वविज्ञेषु स एव गोकरः यस्यात्मबुद्धिः कुणपे त्रिधातुके स्वधिकलत्रादिषु भौम इत्यादिः यत्र तीर्थबुद्धिः सलिलेन कर्हि जनेष्वविघ्नेषु स एव गोकरः। जनेष्वविघ्नेषु स एव गोखरः। Chapter 88. Lord Shiva saved from Vrikshasura. 10.88.8 Shri Bhagavan Uvacha भगवान् वाच Yasya यस्य Aham अहम् Anugruhnami अनुगृह्णामि Harishye हरिष्ये Tat Dhanam धनं Shanaihi शनैः Tataha ततः Adhanam अधनं Yajanti त्यजन्ति Asya अस्य Vajanaha स्वजनाः Dukkha Dukkhitam. दुःखितम्। Let us see the translation. The personality of Godhead said, if I especially favor someone, I gradually deprive him of his wealth. Then the relatives and friends of such a poverty-stricken man abandon him. In this way, he suffers one distress after another. Let us learn this. This is in normal tune. Anushtup Chandas. Shri Bhagavan Uvacha श्री भगवान वाच Yasyaham Anugruhnami यस्याहम् अनुगृह्णामि Harishye Tadhanam Shanaihi हरिष्ये धनं शनैः Tato Dhanam Tyajantyasya ततो धनं त्यजस्य Svajana Dukkha Dukkhitam. दुःखितम्। Two lines. Yasyaham Anugruhnami Harishye Tadhanam Shanaihi. यस्याहम् Tato Dhanam Tyajantyasya Svajana Dukkha Dukkhitam. Purashlok. Yasyaham Anugruhnami Harishye Tadhanam Shanaihi Tato Dhanam Tyajantyasya Svajana Dukkha Dukkhitam.
यस्याहम् अनुगृह्णामि हरिष्येत्तदनं शनैः त्यज्य दुःखितम् You will learn in the tune. Say after me. Shri Bhagavan Uvacha. श्रीभगवानुवाच Yasyaham Anugranami. यस्याहम् अनुगृह्णामि Yasyaham Anugranami. यस्याहम् अनुगृह्णामि Harishe Taddanam Shanaiः. हरिष्येत्तदनं शनैः Harishe Taddanam Shanaiः. हरिष्येत्तदनं शनैः Tato dhanam त्यजन्त्यस्य ततो धनं त्यजन्त्यस्य ततो धनं त्यजन्त्यस्य ततो धनं त्यजन्त्यस्य स्वजना दुःख दुःखितम् स्वजना स्वजना दुःख दुःखितम् two lines. यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः यस्याहम् अनुगृह्णामि यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः यस्याहम् अनुगृह्णामि ततो धनं त्यजन्त्यस्य स्वजना दुःख दुःखितम् ततो धनं दुःखितम् ततो धनं त्यजन्त्यस्य स्वजना दुःख दुःखितम् ततो धनं दुःखितम् पूरा श्लोक यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःख दुःखितम् यस्याहम् अनुगृह्णामि यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःख दुःखितम् यस्याहम् अनुगृह्णामि Hare Krishna. Just show the next one in which mode it is. Oh, it is in Trishtab Chandas. So we'll learn next time. So we'll revise the verses learned today. .82.48. Just listen. आहुश्चते नलिननाभपदारविन्दम् योगेश्वरै हृदि विचिन्त्यम् अगाधबोधैः संसारकूपपतितोत्तरणावलम्बम्
गेहं जुषाम् अपि मनस्युदीयात् सदा नः 10.84.13 यस्यात्मबुद्धिः कुणपेतृधातुके स्वधिकलत्रादिषु भौम इज्यदीः यत्तीर्थबुद्धिसलिलेन कर्हि चेत् जनेष्वविज्ञेषु स एव गोखरः 10.88.8 श्रीभगवान् उवाच यस्याहम् अनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःखदुःखितम् All of you repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Rama Hare Rama, Rama Rama, Hare Hare Hare, Krishna, Hare Hare Rama, Krishna, Hare Hare Hare, Hare, Hare Rama, Hare Rama, Hare Rama, Hare Hare Rama, Rama, Rama Rama, Hare Hare.